ओम श्री गणेशाय नमः। ओम श्री विष्णवे नमः। श्री विष्णु अष्टोत्तर शतनाम स्तोत्रम्। नमाम्यहं ऋषिकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणमनामयम् जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनिगं त्वगहर्तारं नारसिंहं श्रियप्रियम् अनघं त्वं गहर्तारं नारसिंहं श्रियप्रियम् श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयम् श्रीरामं माधवं मोक्षचमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकम् हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्रवक्तां व्याप्तपरावरम् योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरम् मुकुन्दं चापि वैकुण्ठमेकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्राह्मणं ब्राह्मणप्रियम् गोप्रियं गोहितं यज्ञं यज्ञाज्ञं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेद वेदाङ्गपारगम् वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरम् प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्पकरं पुष्कराक्षं च वराहं धरणीधरम् प्रद्युम्नं कामकपालं च व्यासध्यातं महेश्वरम् प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरम् सर्वसौख्यं महसौख्यं सांख्यं च पुरुषोत्तमम् योगरूपं महाज्ञानं योगीशमजितप्रियम् असुरारिलोकनाथं पद्महस्तं गदाधरम् गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपशङ्खं गोपालं च गणाश्रयम् परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्यां कर्मभिः नाम्ना सते नामितो पुण्यकर्ता या स्तौति विष्णुं मन्ता स्तरेण सायाति लोकं मधुसूदनस्य विहाय दोषानि पुण्यभूता नाम्ना शतं महापुण्यं सर्वपातकशोधनम् अनन्तमंसाध्याये जपे ध्यानसमन्वितः नित्यमेव नरः पुण्यः गंगा स्नान फलं लभेत् तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत् नमाम्यहं ऋषिकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणमनामयम् जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनिगं त्वगहर्तारं नारसिंहं श्रियप्रियम् अनघं त्वं गहर्तारं नारसिंहं श्रियप्रियम् श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयम् श्रीरामं माधवं मोक्षचमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकम् हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्रवक्तां व्याप्तपरावरम् योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरम् मुकुन्दं चापि वैकुण्ठमेकरूपं कविं ध्रुवं
वासुदेवं महादेवं ब्राह्मणं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाज्ञं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेद वेदाङ्गपारगम् वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरम् प्रत्यक्षं जामहाहंसं शङ्खपाणिं पुरातनं पुष्पकरं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामकपालं च व्यासध्यातं महेश्वरम् प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरम् सर्वसौख्यं महसौख्यं सांख्यं च पुरुषोत्तमम् योगरूपं महाज्ञानं योगीशमजितप्रियम् असुरारिलोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपशङ्खं गोपालं च गणाश्रयम् परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्यां कर्मभिः नाम्ना सते नामितो पुण्यकर्ता या स्तौति विष्णुं मन्ता स्तरेण सायाति लोकं मधुसूदनस्य विहाय दोषानि पुण्यभूता नाम्ना शतं महापुण्यं सर्वपातकशोधनम् अनन्तमंसाध्याये जपे ध्यानसमन्वितः नित्यमेव नरः पुण्यः गंगा स्नान फलं लभेत् तस्मात् तु सुस्थिरो भूत्वा समाहितमना जपेत् नमाम्यहं ऋषिकेशं केशवं मधुसूदनम् शोधनं सर्वदैत्यानां नारायणमनामयम् जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनिगं त्वगहर्तारं नारसिंहं श्रियप्रियम् अनघं त्वगहर्तारं नारसिंहं श्रियप्रियम् श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयम् श्रीरामं माधवं मोक्षचमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकम् हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्रवक्तां व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठमेकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्राह्मणं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाज्ञं यज्ञवर्धनम् यज्ञस्यापि च भोक्तारं वेद वेदाङ्गपारगम् वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरम् प्रत्यक्षं जामहाहंसं शङ्खपाणिं पुरातनं पुष्पकरं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामकपालं च व्यासध्यातं महेश्वरम् प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरम् सर्वसौख्यं महसौख्यं सांख्यं च पुरुषोत्तमम् योगरूपं महाज्ञानं योगीशमजितप्रियम् असुरारिलोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनम् वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपशङ्खं गोपालं च गणाश्रयम् परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्यां कर्मभिः नाम्ना सते नामितो पुण्यकर्ता
या स्तौति विष्णुमन्ता स्तरेण सायाति लोकं मधुसूदनस्य विहाय दोषानि पुण्यभूता नाम्ना शतं महापुण्यं सर्वपातकशोधनम् अनन्तमंसाध्याये जपे ध्यानसमन्वितः नित्यमेव नरः पुण्यः गंगा स्नान फलं लभेत् तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत् नमाम्यहं ऋषिकेशं केशवं मधुसूदनम् सूदनं सर्वदैत्यानां नारायणमनामयम् जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनिगं त्वगहर्तारं नारसिंहं श्रियप्रियम् अनघं त्वगहर्तारं नारसिंहं श्रियप्रियम् श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयम् श्रीरामं माधवं मोक्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकम् हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्रवक्तां व्याप्तपरावरम् योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरम् मुकुन्दं चापि वैकुण्ठमेकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्राह्मणं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाज्ञं यज्ञवर्धनम् यज्ञस्यापि च भोक्तारं वेद वेदाङ्गपारगम् वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरम् प्रत्यक्षं जामहाहंसं शङ्खपाणिं पुरातनं पुष्पकरं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामकपालं च व्यासध्यातं महेश्वरम् प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरम् सर्वसौख्यं महसौख्यं सांख्यं च पुरुषोत्तमम् योगरूपं महाज्ञानं योगीशमजितप्रियम् असुरारिलोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनम् वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपशङ्खं गोपालं च गणाश्रयम् परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्यां कर्मभिः नाम्ना सते नामितो पुण्यकर्ता या स्तौति विष्णुमन्ता स्तरेण सायाति लोकं मधुसूदनस्य विहाय दोषानि पुण्यभूता नाम्ना शतं महापुण्यं सर्वपातकशोधनम् अनन्तमंसाध्याये जपे ध्यानसमन्वितः नित्यमेव नरः पुण्यः गंगा स्नान फलं लभेत् तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत् नमाम्यहं ऋषिकेशं केशवं मधुसूदनम् सूदनं सर्वदैत्यानां नारायणमनामयम् जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनिगं त्वगहर्तारं नारसिंहं श्रियप्रियम् अनघं त्वगहर्तारं नारसिंहं श्रियप्रियम् श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयम् श्रीरामं माधवं मोक्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकम् हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम्
आनंद ज्ञान संपन्नम ज्ञानदम ज्ञानदायकम अच्युतम सबलम चंद्रवक्ताम व्याप्त परावरम योगेश्वरम जगद्योनिम ब्रह्मरूपम महेश्वरम मुकुंदम चापि वैकुंठमेकरूपम कविम ध्रुवम वासुदेवम महादेवम ब्राह्मणम ब्राह्मण प्रियम गोप्रियम गोहितम यज्ञम यज्ञाज्ञम यज्ञवर्धनम यज्ञास्यापि च भोक्तारं वेद वेदांग पारगम वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं जामहाहंसं शङ्खपाणिं पुरातनं पुष्पकरं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामकपालं च व्यासध्यातं महेश्वरम् प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरम् सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीशमजितप्रियम् असुरारिलोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनम् वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपशङ्खं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्यां कर्मभिः नाम्ना सते नामितो पुण्यकर्ता या स्तौति विष्णुं मन्ता स्तरेण सायाति लोकं मधुसूदनस्य विहाय दोषानि पुण्यभूताः नाम्ना शतं महापुण्यं सर्वपातकशोधनम् अनन्तमंसाध्याये जपे ध्यानसमन्वितः नित्यमेव नरः पुण्यः गंगा स्नान फलं लभेत् तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत् इति श्री विष्णु अष्टोत्तर शतनाम स्तोत्रम् सम्पूर्णम्।